अभिवादये अहमस्मि संजय दत्त सती अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज वार्ता प्रसारणेस्मिन् अथ वार्ताः। प्रधानमंत्री श्री नरेन्द्र मोदी अद्य प्रभाते 11 वादने आकाशवाण्याः मन की बात कार्यक्रमे विविध विषयेषु स्वविचारान् उपस्थापयिष्यति। इदं हि अस्य कार्यक्रमस्य 20वां संस्करणं वर्तते। कार्यक्रमोयम् आकाशवाण्याः दूरदर्शनस्य च सर्वासु आवृत्तिषु साक्षात् श्रुतिगम्यो भविष्यति। अस्य साक्षात् प्रसारणं प्रधानमन्त्रिणः वेबसाइट इति अन्तर्जालीय संजालपुटेऽपि द्रष्टुं श्रोतुं च शक्यते। ईरानेन समं मिथः सम्बन्धान् सुदृढीकर्तुं प्रधानमन्त्री श्री नरेन्द्र मोदी द्विदिवसीय यात्रायै तेहरानं प्रतिष्ठते। यात्रावसरे प्रधानमन्त्री ईरानस्य सर्वोच्च नेतारं अयातुल्लाह अल खुमेनीम् अपि मेलिष्यति। युगपतैव तत्रत्येन राष्ट्रपतिना डॉक्टर हसन रूहानिना सममपि मिथः हितविषयेषु विचारसंवर्षं विधास्यति। ध्येयमस्ति यत् हसन रूहानिनौ निमंत्रणं स्वीकृत्य एव प्रधानमंत्री यात्रां इमां संपादयति। भारतं मध्य एशिया द्वीपे व्यापार निवेशं दृढीकर्तुं ईरानस्य चाबहार जलपोतपत्तने भूरि रूप्यकाणां निवेशं करिष्यति। प्रधानमंत्री ह्यः ओडिशा मुख्यमंत्रिणा नवीन पटनायकेन साकं अनावृष्टि विषये मंत्रणौ उपवेशनम् अकरोत्। श्रीमोदी क्रमशः अनावृष्टि प्रभावित राज्याणां मुख्यमंत्रिभिः साकं उपवेशनं कुरुते। एप्पल समवायस्य मुख्य कार्यकारी टिम कुकः शनिवासरे प्रतिनिधिमण्डलेन समं नवदिल्ल्यां प्रधानमन्त्रिणम् अमिलत्। अत्रावसरे अनेन मोदिनः उपस्थितौ नरेन्द्र मोदी मोबाइल ऐप इत्याख्यं दूरभाषीय तन्त्रमपि उद्घाटितम्। टिम कुकः भारतस्य चतुर्दिवसीय यात्रायां वर्तते। दिल्ल्यां स्वामी नारायण अक्षरधाम मंदिरे स्वामी नारायण अनुसंधान केन्द्रेण उपनिषदो ब्रह्मविद्या इत्याख्या एकागोष्ठी समनुष्ठिता। यत्र षड्दर्शनाचार्येण स्वामी भद्रसेन दासेन श्रोत्रिगणस्य पुरस्तात् तद्विषये गभीर व्याख्यानं प्रस्तुतं। समाजे तत् उपयोगिता च प्रतिपादिता। सर्वेषां प्रश्नानां समाधानं वर्तते, किन्तु यदि केवलं शब्दरूपेणैव उपनिषदां कंठपाठ क्रियते न तेन कोऽपि लाभः। संप्रति द्रुतवार्ताः। अशेषे विदेशे खाद्यान्न पदार्थानां अनावश्यक मूल्यवृद्धिं नियन्त्रयितुं खाद्यमंत्री रामविलास पासवानः ह्यः विभिन्न राज्यानां खाद्योपभोक्तृ विषयाणां मन्त्रिभिः साकं विचारसंवर्षं व्यदधात्। अत्रावसरे कृषिमन्त्री राधामोहन सिंहः प्रत्यपादयत् यत् प्रशासनं त्वरितानुपयोगि जायमानानां कृषि उत्पादानां समुचित भण्डारीकरणार्थं सत्वरं कार्यं विदत्ते। जम्मू कश्मीरे कुपवाड़ायां संजात संघर्षे सैन्यबलेन 5 आतंकवादिनो व्यापादिताः। एकः सैन्याधिकारी ब्रूते यत् गुप्त सूचनाधारेण प्रवर्तिते अभियाने संघर्षोऽयं दुरापन्नः। बिहारे शासनाधिरूढ संयुतेः एकस्य घटकदलस्य सांसदेन मुख्यमन्त्रिणि नीतीश कुमारे वाक्शूलाः आरोपिताः यत् बिहारे कापि विधिव्यवस्था सुष्ठु नैवास्ति। अन्नाद्रमुक नेत्री जे जयललिता तमिलनाडोः राज्यपालम् अमिलत्। शासन विरचनस्य प्रस्तावं च प्रास्तौत्। असमस्य नूतन प्रशासनस्य प्राथमिकता द्वयं प्रतिपादयन्